ओम श्री परमात्मने नमः। अथ भगवद्गीता अथ पंचमाध्यायः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनः योगं च संशसि यत् श्रेया यत् यो योगं तत् मे ब्रूहि सुनिश्चितम्। श्री कृष्ण उवाच भगवान उवाच संन्यासा कर्मयोगाच निःश्रेयस्करो उभो तयो तो कर्मसंन्यासात् कर्मयोगः विशिष्यते। ज्ञेया सा नित्यसंन्यासी यः न दृष्टि न कांक्षति निर्द्वन्द्वा हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बाला प्रवदन्ति न पंडितः एकमपि अस्थितः सम्यक् उभयो विन्दते फलम्। यत् सांख्यैः प्राप्यते स्थानं तत् योगैः अपि गम्यते। एकं सांख्यं च योगं च यः पश्यति सः पश्यति। संन्यासात् तु महाबाहो दुःखमाप्तुम् अयोगतः। योगयुक्ता मुनि ब्रह्म न चिरेण योगयुक्ता मुनि ब्रह्म न चिरेण अगच्छति। योगयुक्ता मुनि ब्रह्म न चिरेण अधिगच्छति। योगयुक्ता विशुद्धात्मा विजितात्मा जितेन्द्रियाः सर्वभूतात्म भूतात्मा कुर्वन्नपि न लिप्यते। नैव किंचित् करोमि इति उक्तां तत्त्वमन्येत नैव किंचित् करोमि इति युक्तः मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्नन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मेषन् निमेषनापि इंद्रियाणि इंद्रियार्थेषु वर्तन्ते इति धारयन्। ब्रह्मणि आदाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न सः पापेन पद्मपत्रमिव अम्बसः। कायेन मनसा बुद्ध्या केवलैः इन्द्रियैः अपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वा आत्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकम्। युक्तः कर्मफलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकम्। अयुक्तः कामकारेण फले त्यक्त्वा निषेधतः। अयुक्तः कामकारेण फले सक्ता निबध्यते। सर्वकर्माणि मनसा संयम्य सर्वकर्माणि मनसा सन्न्यस्य आस्ते सुखं वशी। नवद्वारे पुरे देहि नैव कुर्वन् न कार्यन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्मफल संयोगं स्वभावः तु प्रवर्तते। न आदत्ते कस्यचित् पापं नैव च न चैवं सुकृतं विभुः। अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तत् अज्ञानं तेषां नाशितम् आत्मनः। तेषाम् आदित्यवत् ज्ञानं प्रकाशयति तत्परम्। तद्बुद्धया तदात्मनः तत्निष्ठः तत्परायणः गच्छन्ति अपुनरावृत्तिं ज्ञान निर्धूत कल्मषः।
ज्ञान निर्धूत कल्मषा। विद्या विनय संपन्ने ब्राह्मणे गवी हस्तिने शुनिचैव सोपाकेचो पंडितः समदर्शिनः। पंडितः समदर्शिनः इह एव तैः जिताः सर्गाः येषां साम्ये स्थितं मनः। इह एव तैः जिताः सर्गाः येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। तस्मात् ब्रह्मणि ते स्थिताः। न प्ररसेत प्रियं प्राप्य न उद्विजेत प्राप्य च प्रियम्। स्थिर बुद्धिः सम्मूढा ब्रह्मविद ब्रह्मणि ते स्थिताः। ब्रह्मविद ब्रह्मणि ते स्थिताः। बाह्यस्पर्शेषु असक्तात्मा विन्दति आत्मनि यत् सुखम्। सः ब्रह्मयोगयुक्तात्मा। सः ब्रह्मयोगयुक्तात्मा। सः ब्रह्मयोगयुक्तात्मा ब्रह्मनिर्वाणम् अधिगच्छति। सः ब्रह्मयोगयुक्ता ब्रह्मनिर्वाणं गच्छति। ये हि संस्पर्शा भोगा दुःखयोनया एव ते। ये हि संसर्जा भोगा दुःखयोनया एव ते। आद्यन्तवन्त कौन्तेय न तेषु रमते बुधाः। आद्यन्तवन्त कौन्तेय न तेषु रमते बुधाः। शक्नोति इह एव यः प्राक् शरीर विमोक्षणात् काम क्रोध उद्भव वेगं सः युक्तः सः सुखी नरः। यः शान्तः अंतरारामः तथा अंतज्योति एव यः। यः अंतसुखः अंतरारामः तथा अंतज्योति एव यः। सः योगी ब्रह्मनिर्वाणं ब्रह्मभूतः अधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः छिन्न कल्मषः। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीण कल्मषः। छिन्न द्वेधा यतात्मानः सर्वभूत हिते रतः। सर्वभूत हिते रतः। काम क्रोधानां युक्तानां यतीनां एत चेतसाम्। अभिता ब्रह्म निर्वाणं वर्तते। अभिता ब्रह्म निर्वाणं वर्तते विदितात्मनां। वर्तते विदितात्मनां। स्पर्शान् कृत्वा बहिः बाह्यान् च चक्षुश्चैव अन्तरे भ्रोः। प्राणापानो गतिं रुद्ध्वा नासाभ्य अंतरचारिणो। यत् इंद्रिय मनोबुद्धिः मुनि मोक्ष परायणः। मुनि मोक्ष परायणः वितराग भय क्रोधायः सदा मुक्त एव सः। वितराग भय क्रोधायः सदा मुक्त एव सः। भोक्तारं यज्ञ तपसां सर्वलोक महेश्वरम्। सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं रुच्छति। सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं रुच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यासः
कर्मसन्न्यासयोगः नाम पंचमाध्यायः। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्। इति श्रीकृष्णमर्पणमस्तु।